श्री विष्णु शतनाम स्तोत्रम। श्री गणेशाय नमः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तम् अजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवे नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तम् अजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं। मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णु सायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवे नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं अजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यारेतसंदीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्ययुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णु सायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवे नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं अजमव्ययम् नारायणं गदाध्यक्षं। गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णु सायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवेन्नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं अजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम्। ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम्। इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं। यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवे नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तम् अजमव्ययम्। नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यारेतसं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसंप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम्। इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं। यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवे नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तम् अजमव्ययम्। नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं। त्रिमूर्ति नन्दिकेश्वरम्। रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम्। दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजम्। हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम्। हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं। ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं। ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम्। ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम्। इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवेन्नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं अजमव्ययम्। नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरम्। रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम्। दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजम्। हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम्। हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं। ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं। ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम्। ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम्। इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवे नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तम् अजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्ययुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवे नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तम् अजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं। हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम्। हिरण्यतनुसङ्काशं सूर्ययुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम्। इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णु सायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवेन्नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तमजमव्ययम्। नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरम्। रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यारेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम्। हिरण्यतनुसङ्काशं सूर्ययुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम्। इति नामशतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णु सायुज्यमाप्नुयात्। चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवेन्नरः। अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः।